रामय दुनंदन कल्पिरूप श्री वेंकटाचलपते तव सुप्रभातम् तेनालवैकघनकार सुगन्धितीर्थं दिव्यं वियत्सरिदिदेव घटेषु पूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रतिष्ठाः तिष्ठन्ति वेंकटपते तव सुप्रभातम् भासानुवेदितचारि करोरुहानि सम्पूरयन्ति नदैककुभोदिहङ्गाः श्रीवैष्णवास्तकतमर्थितमङ्गलास्ते धामाश्रयमिति तव वेङ्कटसुप्रभातम् ब्रह्मादयः सुरवराः महर्षयस्ते सन्तः सनन्दनमुखास्त्वथ योगिवर्याः धामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवासनिरवध्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवासनिरवध्य गुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवाः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते इत्थं